वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः नमः ॐ कमलायै नमः ॐ कंतायै नमः क्षमायै नमः क्षीरोदसंभवायै नमः हरिवल्लभायै नमः वसुधायै नमः वसुधारिण्यै नमः कमलायै नमः कंतायै नमः क्षमायै नमः क्षीरोदसंभवायै नमः अनुग्रहपरायै नमः अनघायै नमः प्रकृत्यै नमः विकृत्यै नमः विद्यायै नमः नमः चतुर्भुजायै नमः चन्द्ररूपायै नमः इन्दिरायै नमः शिवायै नमः शिवकर्त्यै नमः सत्यै नमः प्रजनन्यै नमः पुष्टयै नमः दारिद्र्यनाशिन्यै नमः यै नमः शुक्रमाल्याम्बरायै नमः श्रियै नमः भास्कर्यै नमः निलयायै नमः वसुन्धरायै नमः उदाराङ्गायै नमः धनधान्यकर्यै नमः सिद्धयै नमः वरलक्ष्म्यै नमः वसुप्रदायै नमः मंगलदेव्यै नमः विष्णुवक्षस्थलस्थितायै नमः विष्णुपत्यै नमः दारिद्र्यध्वंसिन्यै नमः देव्यै नमः చంద్రవదనాయ నమః చంద్రాయ